ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकम् 18 श्लोक 1। जातस्य जातस्य ध्रुवकुल ध्रुवकुल एव एव जातस्य ध्रुवकुल एव जातस्य ध्रुवकुल एव तुङ्गकीर्तेः तुङ्गकीर्तेः जातस्य ध्रुवकुल एव तुङ्गकीर्तेः जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी अङ्गस्य व्यजनी सुतः स वेननामा सुतः स वेननामा सुतः स वेननामा सुतः स वेननामा अङ्गस्य व्यजनी सुतः स वेननामा अङ्गस्य व्यजनी सुतः स वेननामा जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यत् दोष यद्दोष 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 व्यथितमतिः व्यथितमतिः यद्दोषव्यथितमतिः यद्दोषव्यथितमतिः स राजवर्यः स राजवर्यः यद्दोषव्यथितमतिः स राजवर्यः यद्दोषव्यथितमतिः स राज्यवर्यः त्वत्पादे त्वत्पादे निहितमना निहितमना वनं गतः अभूत् वनं गतः अभूत् वनं गतोऽभूत् वनं गतोऽभूत् त्वत्पादे निहितमना वनं गतोऽभूत् त्वत्पादे निहितमना वनं गतोऽभूत् यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनी सुतः स वेननामा यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमना वनं गतोऽभूत्